अथ श्रीमल्हारी वज्रपञ्जरस्तोत्रम्। श्रीस्कन्द उवाच। शरणागतदीनार्ति हरणं शरणं मम, आयुरारोग्यदं वन्दे श्रीमन्मार्तण्डभैरवम्। महायुद्धे विवादे च महाकलहपातने, यशो विजयदं वन्दे श्रीमन्मार्तण्डभैरवम्। पथिचोराकुलेरण्ये महाहिंस्रादिभिर्युते, त्रातारं जगतां वन्दे श्रीमन्मार्तण्डभैरवम्। महादुष्टजने देशे महापर्वतरोहणे, महाभयहरं वन्दे श्रीमन्मार्तण्डभैरवम्। नदीनदसमुद्रे वा दावाग्नौ गिरिकन्दरे, रक्षितारमहं वन्दे श्रीमन्मार्तण्डभैरवम्। एभिर्यः पञ्चभिश्लोकैस्त्वां नमस्कुरुते जनः, ततः करोति यत्कार्यं तस्य सिद्धिं कुरु प्रभो। श्रीमल्लारे महादेव पाहि मां करुणाकर, सर्वसिद्धप्रदाता त्वं श्रीमन्मार्तण्डभैरव। निरन्तरायं च निरन्तरायं, निरन्तरायं कुरु मे प्रसादं, निरन्तरायं च निरन्तरायं, निरन्तरायं कुरु मे महेश। कुलदैवतमस्माकं श्रीमन्मार्तण्डभैरवः, पायादपायात् सर्वान्नः सर्वदा सर्वदः सताम्। यदक्षरपरिभ्रष्ट मात्राहीनं च यद्भवेत्, तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। अनेन प्रीयतां देवं श्रीमन्मार्तण्डभैरवः।